अथैकसप्ततितमोऽध्यायः श्रीस्तुदीतमाकर्णदेवर्षे बुद्धौ ब्रवीत्सभ्यानामतमाज्ञाय कृष्णस्य च महामतिः उद्धव उवाच यदुक्तं शुनः देवसाचिव्यं यक्षतस्त्वया कार्यं वै त्रश्वसे यस्य रक्षाभिशरणैषिणां निष्कल्पं राजत्वेन दिक्चक्रजैनाविमो अतो जराजयः उभयार्थो मतो मम अस्माकं च महामृतो हि तेनैव भविष्यति यशश्चितमो इन्दः राज्ञो बद्धान् विमुञ्चतः स वै दुर्विषयो राजा नागाय पतमो बलीनामविजान्येषां भीमं समबलं विनः द्वैरथे चिन्तये तव्यो माशताक्षो हि दीन्तः ब्रह्मण्योऽभ्यर्थितो विप्रैर्नप्रत्याख्यादिकार्हिचित् ब्रह्मवेशधरो गत्वा त्वं भिक्षेदमुपोदरः अनिष्यति प्रसन्देहो द्वैरथे तव सन्निधौ निमित्तं परमीशस्य विश्वसर्गनिरोधयो हिरण्यगर्भशरभस्य कालस्य आरोपिणस्तवः गायन् झालं एक हे अध्याय झालं का मग गायन्ति ते विशदकर्मगृहे जुयुर्विहुराज्ञां शत्रुवदमात्मविमोक्षणञ्च गोप्य च कुञ्जरपतेः जनकात्मजायाः विश्रोष्यरब्धशरणहमो वयं च जरासन्दवधकृष्णा घोर्यरथायोपकल्पते प्रायः पाकविपाकेन तव चाभिमतः क्रतुः शिशुकुवाचः इत्युक्तभवजो राजन् सर्वतो भद्रमच्युतं देवर्षिर्यदो बुद्धाच्च कृष्णस्य प्रत्यपूयम् अथादिशत्रयाणाय भगवान् देवकीयुतः वृत्तान्दार्वजेत्रादीन् अनुज्ञाप्य गुरुन्दुभो निर्गमय्यावरोधान् स्वान् सुतूतान् सवत्सलान् सङ्कर्षणोज्ञाप्य यधुराजं च शत्रुहन्तिको पनीतं स्वर्धमारुहत् गरुडध्वजम् तथोतद्वीपभटुराजनायकैः करालयः प्रतिपदात्मसेनयः मृदङ्गभेयः नकशङ्कगोमुखैः प्रघोषघोषकृतुभो निराक्रमत् युवालिकाञ्चनशिल्पः विरचितं सात्विकः प्रतिमनुः सुकृतः यो वराम्बराभरणविलेपनस्सजः सुसंवृतः मृभिरसीचर्मपाणिभिः रोष्टगोमहिषधराश्वतर्यणः करेणुभिः परिजनवारयुतः गुणङ्गितः कटपतिः कम्बलाम्बरा विपस्करः युवधीः सर्वतः बलं बृहत् द्वयपटक्षत्रचामरैवरायुधाभरणकिरीटवर्णिवेवनमभिः दिवांसुभिः सुम्लकबम्बभौरवे यथा नवः शुभिरतिलिङ्गिरोर्विभिः यतो मुनिः युगपतीनाशभारितः प्रणम्यन्तं हृदि विदधत् विधाय विहायसः निशम्य तद्व्यवहितमाहुतारणो मुकुन्दसन्दर्शनानिर्वृतेन्द्रियः राजदूतो वाहितं भगवान् कृष्णेन्द्रिरामाभैष्वदूतभद्रमो घातयिष्यहन्नाग्रहम् इत्युक्तः प्रसिद्धो दूतो यथा पदवदान्नृपान् तेऽपि सन्दर्शनं शोकैः प्रक्षैः प्रत्यैक्षण्यन्मुमुक्षवः आनर्तसौ वीरमनुस्तीर्त्वा विनशनं हरिः गिरिन्नदीः रतीयाय पुरग्रामुर्जः करान्ततोः विषकृतिं दीर्घां कुन्दोतसर्पिं पञ्चालानधमस्यांशः चक्रप्रस्थमथामगमात् तमुपागतमाकर्णपीतो दुर्दर्शनूनामयः कशत्रुर्निरगः सोपाध्यायशुरुतः गीतवाचित्रघोषेण ब्रह्मघोषेण भूयसाभ्ययाधुर्येकेजं प्राणाः प्राणनिपातः दृष्ट्वा विकीर्णहृदयः कृष्णं स्नेहेन पाण्डवः चिराः दृष्टं प्रियतमं सस्वजेथ पुनः पुनः दौर्भ्यां परिष्पज्जरसः मलालयं मुकुन्दगात्रं नुपतिघटाशुभः लेभे कराहं निवृत्तिमश्रुलोचनो उष्यत्तनुर्विस्मृतलोकविभ्रमः तन्मातुलेहं परिरभ्य नित्यो भीमस्मयन् प्रेमयवः कुलेन्द्रियः यवौ किरीटितसुरुत्तमं मुदा प्रवृद्धबाष्पः परिरेभिरेच्युतम् अर्जुनेन परिष्वक्तो यमाभ्यामभिवादितः ब्राह्मणेभ्यो नमस्कृत्य बुद्धेभ्यः चेताहृतः मानीतो मानयामास कुरुसुञ्जयकैकयः सूतमागतगन्धर्वः वन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणा कनवगोमुखैः ब्राह्मणाश्च हरविन्दाक्षं तुष्टूर्णन्नुतुर्जगुः एवं सुरभिपर्यस्तः पुण्यश्लोकसुधानिः तं स्तूयमानो भगवान् विवेशालङ्कृतं पुरम् संसक्तवर्णपूर्णां मदगन्धगोयैर्चित्रद्विजैः कनकपूर्णपूर्णकुम्भैः दुष्टात्मभिर्नवदुकूलविभूषणस्तद्गन्धैर्युवतिभिश्च विराजमानं मुद्यप्रदीपवर्गे परिसत्मजाल निर्याभूपरुचिरं विलसत्पताकं मूर्धन्यहेमकलशैर्रजतोरुपुङ्गैः तुष्टं ददर्शभवनैः गुरुराजधामः प्राप्तं निशम्यनलोचनकानरात्मौष्ठोक्तं
त्रिलोक्यवेश्लः यदकेशकुहूलबन्धः सद्यो विसृष्टगुहकर्मपतिं च कल्पे द्रष्टुं युवतयः स्मरणेन्द्रमार्गे तस्मिन् सुतङ्कुलैवाश्वरथः विपत्निः कृष्णं सभारिमुपलभ्य गुरुवादिमूढः नार्योदिकीर्कुर्मैर्मनजोपगुह्य सुस्वागतं विदधोत् मयवीक्षितेन यः अतिरिक्तकुन्दवत्निः तारा यथोरुकतः किमकार्यमूढिः यत्कृशां पुरुषमौरुहारुदारः स लीलावरूकलयो सभमातमोतिः तत्र तत्रोपसङ्गम्य पौरामङ्गलपानयः चक्रुः सपधियां कृष्णाय श्रीमुख्यः तैरुतः अन्तःपुरजनैः प्रीत्या मुकुन्दफुल्ललोचनैः स सम्भ्रमैरभ्युपेतः प्राविशद्राजमन्दिरं तथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं गीतात्मोत्थाय पर्यङ्कः ससुषा परिशश्वजे गोविन्दं गुहमानीय देवदेवेशमान्तः पूजायां नाविदत्युक्तं प्रमोदोपहतो नृपः पितृश्वशूर्गुरुश्रीणां कृष्णचक्रेऽभिवादं प्रयन्त्यकृष्णया राजन् भगिन्या चाभिवन्तः श्वश्वा सञ्चोदिता कृष्णपत्तिश्च सर्वशः नडिचरुक्मिणीं सत्यां नग्रहां जां भवति तथा कालिन्यमित्रबिन्दाः च शैभ्यां नागरितिं श्रीम् अन्याश्चाभ्यगतायास्तु वासश्रमण्डनादिभिः सुखं निवासयामास धर्मराजोजनार्दनं स सैन्यं सानुगामात्यं सभार्यञ्जनपं नपं तर्पयित्वा खण्डवेन वह्निं फाल्गुसंहितः मोचयित्वा वयैनः रात्रेर्व्यासरहात्तः उवासगतिजन्मासाम्राज्ञः देचिकेधया विहरणदमारुह्य फाल्गुनेन भटैरुक्तः दीपितभागवती महापुरुषः सपतितमहाश्री कृष्णार्पणमस्तु गोपालकृष्णभगवान् की जय सद्गुरुनाथ महाराज की जय नाहं कर्ता हरिः कर्ता